ओम नमो भगवते वासुदेवाय। दशकम 59 वेणुगानवर्णनम्। त्वद्वपुर्नवकलाय कोमलम् प्रेमदोहनमशेषमोहनम् ब्रह्मतत् त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुहुरन्यहं स्त्रिया मन्मथोन्मथितमानसा क्रमात्त्वद्विलोकनरतास्ततस्तता गोपिकास्तवन से हिरे हरे काननोपगतिमप्याहर्मुखे निर्गते भवति दत्तदृष्टया त्वद्गतेन मनसा मृगेक्षणा वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकथयाभिरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्ययाकलितपादमास्थिता प्रत्यपूरयत वेणुनालिकां मारबाणधुतखेचरीकुलं निर्विकारपशुपक्षिमण्डलम् द्रावणं च दृशदामपि प्रभो तावकं व्यजनि वेणुकूजितं वेणुरन्ध्रतरलाङ्गुलीदलं ताळसञ्चलितपादपल्लवम् तल्यस्थितं तव परोक्षमभ्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गना निर्विषङ्गभवदङ्गदर्शिनी खेचरी खगमृगान् पशूनपि त्वल्पद प्रणयिकाननं च ता धन्य धन्यमिति नन्वमानयन् आपिबेयमथरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतोबत कृतं दुराशयेत्याकुला मुहुरिमास्तमामुहन् प्रत्यहं च पुनरित्थम् अङ्गनाश्चित्तयो निजनितादनुग्रहान् बद्धरागविवशा त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम् रागस्तावज्जायते हि स्वभावाल् मोक्षोपायो यत्नतः स्याल् न वा स्याल् तासां त्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेशा।
सर्वत्र गोविंद नाम संकीर्तनम् गोविंद गोविंदा।